Rukmini and Satyabhama's This Kalyanotsava is a wonderful celebration where the Lord sanctions the desire of the devotees. All of us, as devotees, when we hear the pastimes of Lord Krishna, we feel how sweet and nectarian they are. We immediately want to participate in them. And the Lord gives us such opportunities of great service through these activities such as Kalyanotsava. Just behind the screen in a few minutes, their lordships, Shri Krishna, Rukmini and Satyabhama, being very beautifully decorated. स्वस्ति न इंद्र वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ नमः सदसे नमः सदसस्पतये नमः सकीनां पुरोगाणां चक्षुषे नमो धिवे नमः पृथिव्यै सप्रतसभां मे गोपाय ये च सभ्याः सभासदः तानिन्द्रियावत कुरु सर्वमायुरुपासतां सर्वेभ्यो श्रीगौभवादिषष्टि संवत्सराणां मध्ये श्रीप्लवनाम संवत्सरे उत्तरायणे वसन्त ऋतौ चैत्रमासे कृष्णपक्षे षष्ठम्यां शुभदितो भानुवासरिक्तायां पूर्वाषाढनक्षत्रयुक्तायां सध्ययोगे वनचक्रणे एवं गुणविशेषणविशिष्टायाम् अस्यां शुभदितो श्रीभगवदाग्नेयावगतकिङ्कररूपम् श्री रुक्मिणी सत्यभामा समेत प्रसन्न वेणुगोपाल स्वामिनः प्रीत्यर्थम् अस्य देवदेवोत्तमस्य देवता सार्वभौमस्य अखिलाण्डकोटि ब्रह्माण्ड नायकस्य श्री रुक्मिणी सत्यभामा समेत प्रसन्न वेणुगोपाल स्वामिनः प्रीत्यर्थे गरुड विश्वक्सेन दिव्य परिवार परिवृतस्य श्री रुक्मिणी सत्यभामा समेत प्रसन्न वेणुगोपाल स्वामिनः प्रीत्यर्थम् अस्मिन् शुभ शोभन दिवसे प्रातः कालः श्री स्वामिनः शक्ते ओषडे नमो भगवते दर्शना गच्छ गच्छ ओम भूः दर्शनमावाहयामि ओम भुवः दर्शनमावाहयामि ओम स्वः दर्शनमावाहयामि ओम भूर्भुवः दर्शनमावाहयामि आवाहितः दर्शनाय नमः ध्यायामि ध्यानं समर्पयामि ध्यायं ध्यानं समर्पयामि शङ्खं विद्धानं वज्रकेतुं हलमुशलगदा कुन्तमुक्तिप्रदं श्वं ज्वालाकेशं त्रिनेत्रं ज्वलनरदं हारकेयूरभूषं ध्याये षट्कोणसंस्थं सकलप्रजनप्राणसंहारचक्रम् भोगण्डं वारणाण्डं परवरविरडं ढम्पडं भोरुडम्पम् ढिं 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 ढिडिम्बं दहमपि दहमैजम्पजम्पैष्मे मनपगामिनी यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वामृतमध्यामस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवी जुषताम् तां सोऽस्मिता हिरण्या प्राकारमात्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियल्लोके देवदुष्टामुदारां तां पद्मनेमीगं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तस्मिन्नदे विष्णोर्यत्परमं पदम् साक्षितां देवताभ्यो नमः लक्ष्मीनारायणदेवतमावाहयामि स्थापयामि पूजयामि सुप्रीतः सुप्रसन्ना वरदा भवन्तु कर्पूरमङ्गलम् देवताभ्यो नमः
यज्ञोदेवताभ्यो नमः ओम भोः भोः स्वाहा ओम भूर्भुवस्वाहा यज्ञोदेवताभ्यो नमः आवाय यज्ञोदेवताभ्यो नमः भोः भुवः स्वाहा ब्रह्मणे नमः ओम भोः यज्ञोदेवताभ्यो नमः भोः स्वाहा यज्ञोदेवताभ्यो नमः स्वाहा यज्ञोदेवताभ्यो नमः आवाय यज्ञोदेवताभ्यो नमः सुप्रीता सुप्रसन्ना वरदा भवन्तु ओम वेदात्मना विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् ओम यज्ञो देवताभ्यो नमः भूः भुवः स्वाहा ओम भूर्भुवः स्वाहा ओम देवताभ्यो नमः ध्यायामि यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शांति शांति शांतिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद समोमं विश्वतो वृत्वा अत्यधिष्ठदशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन् कुल पर्वतोरुद्भागे श्रीशैल प्राक्पदस्ये गंगा सरो नर्मदा कावेरी प्रियोर्मध्यदेशे स्वामिवन्ति कुरुक्षेत्रे समभूर्मध्यमरेखायां पुरसमुद्रे पश्चिमे पान्ते दण्डकारण्ये प्रजापति क्षेत्रे भौम भौम परब्रह्मनिरुक्ता अहंकार ब्रह्मणोति द्वितीय प्रार्धे तृतीये यामे सप्तम वैवस्वतमन्वन्तरे सप्तयुगानिष्टकम्यातमो मासी भ्रामिते श्रीमते प्रभादिषष्टि संवत्सराणां मध्ये श्री प्लवनाम संवत्सरे श्री उत्तरायणे वसंत ऋतो चैत्रमासे कृष्णपक्षे षष्ठम्यां शुभदितो भानुवासरुक्तायां पूर्वाषनक्षत्रयुक्तायां सद्योग्यमणिकरणे एवं गुणविशेषणविशिष्टायाम् अस्यां शुभदितो अष्टोत्तरशतसंहिताशास्त्र भगवत्शास्त्र दिव्य श्री पांचारात्रकमोक्त प्रकारेण all who are representing themselves to Rukmini Satyabhama side, kindly repeat after me. श्रीमद अनंत गरुड़ विश्वक्सेन श्रीनिताय गौरंगः शील प्रभुपादः पूर्वाचार्यः यथाशक्ति सालंकृत कन्यादानम् अहं करिष्ये कन्यां कनक संपन्नां कनकाभरणैर्युतां दास्यामि विष्णवे तुभ्यं विष्णुलोकाजगेशया कन्या कनक संपन्नां कनकाभरणैर्युतां दास्यामि विष्णवे ओम मांगल्यं तन्तुनानेन जगज्जीवन हेतुना कंठे भद्राभि शुभगे भक्तानां मंगलं कुरु मांगल्यं तन्तुनानेन जगज्जीवन हेतुना कंठे भद्राभि शुभगे भक्तानां मंगलं कुरु यन्मंगलं सहस्राक्षे सर्वदेवा नमस्कृते वृत्ते भवति समवरत् तत्ते भवतु मंगलम् यन्मंगलं सुपर्णस्य विनतायत् कल्पयावृतम् अमृतापातयानस्ते तत्ते भवतु मंगलम् अमृतोत्पादने ध्यत्यावृतो व्रतधरस्य यत् आद्यते यो ब्रह्मा ब्रह्मण उज्जहार प्राणे शिरा कृत्यवासा पिनाकी एषानो देवस्सन आयुर्दधातुर्हुवे गृहाणा विभ्राजमानः शरीरस्य विभ्राजमानो रसस्य रोचमानो वृतेन Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare Hare
Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama